हरि ओम् नमः सर्वेभ्यः। सर्वे कुशलिनः इति चिन्तयामि। अद्य लघु अभ्यासं कुर्मः। अहम् एकां कथां वदामि। अहं यां कथाम् वदामि तां कथां भवन्तः पुनः मां वदन्तु। उदाहरणं सम्पूर्णकथाम् इति न, एकं वाक्यं, किमपि एकं वाक्यं स्मरन्तु। कथायाः एकं वाक्यं स्मरन्तु। कथाम् एकं वाक्यं स्मृत्वा तद्वाक्यं पुनः अत्र आगत्य वदन्तु। शक्यते वा? अस्तु, इदानीं कथां शृणुमः। एकः भिक्षुकः अस्ति। एकः भिक्षुकः अस्ति। सः प्रतिदिनं भिक्षार्थं गृहं गृहं गच्छति। अत्र प्रतिदिनं सः प्रातःकाले उत्तिष्ठति, एकं गृहं गच्छति, तत्र भिक्षायाः याचनं करोति, पुनः अन्यं गृहं गच्छति, तत्रापि भिक्षायाः याचनं करोति, तत्रापि भिक्षां करोति। एवं प्रतिदिनं गृहं गृहं गच्छति, भिक्षाटनं करोति। एकदा माता आगच्छति, अन्नं ददाति भिक्षुकस्य कृते। एकदा कश्चन पुरुषः एकः आगच्छति, पुरुषः धनं ददाति। बालिका आगच्छति, भिक्षुकस्य कृते फलं ददाति, नो चेत् चाकलेहं ददाति। बालकः आगच्छति, भिक्षुकस्य कृते जलं ददाति। एवं भिक्षुकः प्रतिदिनं भिक्षाटनं करोति। किमपि यद् भवति तत्सर्वं स्वीकरोति। स्वजीवनं सः एतादृशं यापयति स्म। एवमेव 15 वर्षाणि अभवन्। 15 वर्षाणि अभवन्। 15 वर्षाणि सः भिक्षाटनं कृतवान्। इदानीं तस्य वयः अधिकम् अभवत्। इदानीं वृद्धः अस्ति सः। परन्तु एतावत् कालेन यद्यत् धनं सः प्राप्तवान्, तत् धनं सः रक्षितवान्। यावत् शक्यं तावत् धनं सः रक्षितवान् प्रतिदिनम्। इदानीं 15 वर्षाणि अभवन्। तस्य समीपे बहु धनम् अस्ति। सः चिन्तयति, अहं किं करोमि इति सः चिन्तयति। तस्य समीपे एकस्मिन् स्यूते बहु धनम् अस्ति। सः चिन्तयति, अहं किं करोमि इति। अनन्तरं सः निर्णयं करोति, अत्र बहु धनम् अस्ति, अहं काशीनगरं गच्छामि। काशीनगरं गत्वा तत्र विश्वनाथ देवस्य दर्शनम् अहं करोमि इति सः चिन्तयति। तथा एव सः पादाभ्यां काशीनगरं गच्छति। बहु दिनानि अभवन्। अन्ते काशीनगरम् आगच्छति। इदानीं सः काशीनगर विश्वनाथ देवालयं पश्यति, आनन्दम् अनुभवति। इदानीं चिन्तयति, साक्षात् शिवस्य दर्शनपूर्वम् अहम् एकवारं स्नानं कृत्वा अहं विश्वनाथ दर्शनं करोमि इति सः चिन्तयति। किं चिन्तयति? साक्षात् विश्वनाथ दर्शनात् पूर्वम् एकवारं स्नानं करोमि। तत्र गङ्गानदी अपि अस्ति खलु काशीनगरे। काशीनगरे गङ्गानदी अस्ति। गङ्गानद्याम् एकवारं स्नानं करोमि। स्नानं कृत्वा विश्वनाथदर्शनं करोमि इति सः चिन्तयति। परन्तु तत्र तस्य समीपे बहु धनम् अस्ति। सः चिन्तयति, अहं कुत्र स्थापयामि एतद् धनम् इति सः चिन्तयति। चिन्तयित्वा एकम् उपायं करोति। किं? तत्र गङ्गानद्याः तीरम् अस्ति खलु, द रिवर् बेङ्क्। गङ्गानद्याः तीरे एकं खननं करोति। सो खननम् इस् डिगिङ्ग्। सो एकं खननं करोति।
कृत्वा तत्र धनं स्थापयति, पुनः तत्र उपरि सिकतया पूरयति. सिकता इस् द सैण्ड्. सिकतया पूरयति, पुनः चिन्तयति अहम् अत्र धनं स्थापितवान् इति अहं कथं जानामि. अतः स्मरणार्थं सः किं करोति, तस्य उपरि एकं शिवलिङ्गं करोति. सः अवगच्छन्ति वा? प्रथमं खननं कृतवान्, धनं स्थापितवान्, तत् पूरयितवान् सिकतया, पुनः तस्य उपरि एकं शिवलिङ्गं करोति, पुनः शिवलिङ्गस्य उपरि पुष्पं स्थापयति, वन्दनं करोति. इदानीं स्नानार्थं गच्छति. इदानीम् अन्यः एकः पुरुषः तत्र आगच्छति. सः पश्यति, ओ अत्र एकः नद्यां स्नानं करोति, अत्र एकं शिवलिङ्गम् अस्ति. सः किं चिन्तयति, ओहो अयम् एषः अत्र सम्प्रदायः अस्ति. किं तद्, स्नानतः पूर्वम् एकं शिवलिङ्गं कुर्मः, तदनन्तरं स्नानं कुर्मः इति एकः सम्प्रदायः अस्ति इति सः चिन्तयति. चिन्तयित्वा सः किं करोति, सः अपि अस्य शिवलिङ्गस्य पार्श्वे, इन् द नेक्स्ट टू द शिवलिङ्ग, सः अपि एकं शिवलिङ्गस्य निर्माणं करोति सिकतया. वित् द सैण्ड् ही मेक्स् अनदर् शिवलिङ्ग. अण्ड् सः अपि यथा भिक्षुकः कृतवान् तथैव एषः अपि पुष्पं स्थापयति, पुनः स्नानार्थं गच्छति. पुनः अन्यः 3 जनाः आगच्छन्ति. ते पश्यन्ति, ओहो अत्र पुरुषद्वयं तत्र नद्यां स्नानं करोति, अत्र लिङ्गद्वयम् अस्ति, ओहो अत्र अयं सम्प्रदायः अस्ति, लिङ्गं करणम् अनन्तरं स्नानम् इति. पुनः ते 3 जनाः अपि आगच्छन्ति, 3 लिङ्गानि कुर्वन्ति, 3 पुष्पाणि स्थापयन्ति, पुनः स्नानार्थं गच्छन्ति. पुनः अन्ये जनाः अपि आगच्छन्ति, ते अपि पश्यन्ति, ते अपि एतादृशमेव लिङ्गं, पुष्पं, वन्दनं, स्नानं, लिङ्गं, पुष्पं, वन्दनं, स्नानं, लिङ्गं, पुष्पं, वन्दनं, स्नानम् एवमेव कुर्वन्ति. इदानीं भिक्षुकः स्नानं समाप्य बहिः आगच्छति, नदीतः बहिः आगच्छति. आगत्य इदानीं स्नानं समाप्तम्, इदानीम् अहं धनं स्वीकृत्य दर्शनार्थं गच्छामि इति आगतवान्. सः पश्यति, सः कुत्र शिवलिङ्गम् इति द्रष्टुम् आगच्छति. तत्र पश्यति, तत्र सर्वत्र शिवलिङ्गानि एव. अत्र एकं शिवलिङ्गं नास्ति, शिवलिङ्गद्वयं नास्ति, 3 वा न सन्ति, बहूनि शिवलिङ्गानि तत्र सर्वत्र सन्ति. सर्वत्र अपि पुष्पाणि अपि सन्ति. अतः किं लिङ्गं सः कृतवान् इति सः न ज्ञातवान्. अतः इदानीं सः वदति, ओहो देव मम धनं नष्टम् इति सः वदति. अतः सः दुःखितः अपि भवति. अतः कथायाः आशयः कः इत्युक्ते, वयं सर्वे अपि अन्ये जनाः किं कुर्वन्ति इति दृष्ट्वा कारणम् अज्ञात्वा वयं किमपि कार्यं कुर्मः. तथा मा कुर्मः. यत्किमपि वयं कार्यं कुर्मः तदानीं तत्र किं कारणम् इति ज्ञात्वा तत् कार्यं करणीयम् इति अत्र कथायाः नीतिः, आशयः भवति. अस्तु वा? इदानीं कथाम् अवगच्छन्ति वा? इदानीम् अत्र के कथाम् अवगतवन्तः इति तत्र चाट् मध्ये प्रेषयितुं शक्नुवन्ति वा? कथा सम्यक् अस्ति वा? अस्तु, इदानीं
वाट् वास् द मारल् तदेव वयं यत् कुर्मः कारणं ज्ञात्वा किमर्थम् इति ज्ञात्वा वयं कार्यं कुर्मः इत्येव तत्र आशयः कथायाः। अस्तु, इदानीं मम कार्यं समाप्तम्। इदानीं भवतः कार्यमस्ति अत्र कथायाः एकं वाक्यं यत्किमपि भवन्तः स्मरन्ति तद्वाक्यमेकं वदन्तु। हरि ओम् महोदय। हरि ओम्। एकः भिक्षुकः अस्ति। सम्यक्, उत्तमम्। हरि ओम् महोदय। हरि ओम्। सः प्रतिदिनं भिक्षुकार्थम् एकं गृहं गच्छति। सम्यक्, अस्तु। भिक्षुकः सर्वभिक्षां स्वीकरोति। वयं 15 वर्षाणि सह भिक्षाटन कृतवान्। 15 वर्षाणि भिक्षाटनं कृतवान्। अस्तु, सम्यक्। भिक्षुकः 15 वर्षाणि भिक्षाटनं कृतवान्। सः बहुनि धनं प्राप्तवान्। बहुधनं प्राप्तवान्, सम्यक्। बहुधनं प्राप्तवान्। सः रक्षितवान्, धने रक्षितवान्। धनं रक्षितवान्, सम्यक्। ओके, धनं रक्षितवान्। आम्। सः चिन्तयति अहं किं करोमि। आम्, अहं किं करोमि इति सः चिन्तयति। अहं किं करोमि इति सः चिन्तयति, सम्यक्। सः धनस्यूते स्थापयति। काशी विश्वनाथ दर्शनम् इच्छति। दर्शनार्थं गच्छति। स्नानं करोति। He wanted to take a bath first. स्नानं कृत्वा दर्शनं करोमि इति सः चिन्तयति। स्नानं कृत्वा दर्शन इच्छति। आम्, अस्तु, सम्यक्। ओके, इतोपि वाक्यानि सन्ति चेत् पुनः अग्रे आगच्छतु, चिन्ता नास्ति। सः पादेन काशीनगरे आगच्छति। काशीनगरम् आगच्छति। सः साक्षात् काशीनगरम् आगच्छति। तत्र साक्षात् शिवस्य दर्शनं करोमि इति चिन्तयति। किन्तु स्नानं कृत्वा दर्शनं करोमि इति चिन्तयति। करोमि इति चिन्तयति। किन्तु स्यूते धनम् अस्ति। एकम् उपायं चिन्तयति। नदीतटे खननं करोति। स्यूतं स्थापयति और सिकतया पूरयति। आम्, सम्यक्। तत्पश्चात् एकं शिवलिङ्गं करोति। पुष्पं स्थापयति। स्नानार्थं गच्छति।
स्नानार्थं गच्छति। उत्तमं, सम्यक्। एकः भिक्षकः अटति, पुरुषाः धनं ददाति, बालिका जलं ददाति, महिलाः भोजनं ददाति। कस्य कृते ददाति? महिला कस्य कृते भोजनं ददाति? I didn't get the question. कस्य कृते means महिला भोजनं ददाति। कस्य कृते? बालकः मित्रस्य कृते पुस्तकं ददाति। महिला कस्य कृते भोजनं ददाति? भिक्षुकस्य कृते। भिक्षुकस्य कृते। आम्, सम्यक्। अस्तु। भिक्षुकः, तो एकः पुरुषः तत्र आगच्छति। दृष्ट्वा सः चिन्तयति इति साम्प्रदायम् अस्ति। एषः सम्प्रदायः अस्ति। एषः सम्प्रदायः अस्ति। तर्हि आमां वदतु। अतः ततः पुरुषः अपि पुरुषः अपि लिङ्गं स्थापयति, पुष्पं स्थापयति, पूजां वन्दनं करोति, स्नानार्थं नदीं गच्छति। सम्यक्। अत्र सम्भाषणे कथं भवति चेत्, ओहो, एतादृशः एकः सम्प्रदायः अस्ति इति चिन्तयामि, अतः अहमपि लिङ्गं करोमि, अहमपि पूजां करोमि, अहमपि स्नानार्थं गच्छामि इति सः चिन्तयति। सः तथैव करोति। अत्र भावना आवश्यकी। अस्तु, चिन्ता नास्ति। अहं काशीनगरं गत्वा विश्वनाथदेवस्य दर्शनं करोमि, गङ्गानद्या एकवारं स्नानं करोमि इति सः चिन्तयति। सम्यक्, उत्तमम्। अस्तु, सर्वे वाक्यानि उक्तवन्तः इति अहं चिन्तयामि। इदानीं वयं कक्ष्यां समापयामः। एतादृशमेव यथा शक्यं तत्र भवन्तः यदि कुत्रापि गच्छन्ति, संस्कृतेन एकवारं चिन्तयन्तु। यदि भवन्तः कार्यालये भवन्ति चेत् एकवारं चिन्तयन्तु, अहमद्य सायङ्काले विपणिं गच्छामि, शाकानि क्रेष्यामि, अनन्तरं गृहं गमिष्यामि। एवं भवन्तः स्वयं चिन्तयन्तु संस्कृतभाषया। पुनः अन्वेषणं कुर्वन्तु, नूतनपदानाम् अन्वेषणं कोशे कुर्वन्तु। तदानीम् एतादृश सम्भाषणं सरलं भवति। यदि अधिकं सम्भाषणं भवति तदानीं तत्र सम्भाषणे विद्यमानः भावः अपि सम्यक् भवति। The expressions which you generally do in other languages, that you can also get such expressions in this language also. That can happen only यदा वयम् अधिकं चिन्तनं कुर्मः, तदानीमेव एतादृशभावः सम्यक् भवति सम्भाषणे। अतः पुनः एतादृशम् अभ्यासं करिष्यामः। प्रायशः एषा कक्षा सम्यक् आसीत् इति अहं चिन्तयामि। चिन्तयित्वा प्रार्थनया अहं विरमामि। अस्तु, धन्यवादः। वयं पुनः अग्रिमसप्ताहे मिलिष्यामः।